आयुविनशं संभाषणं मातापुत्रयोः अहम् आगतवती विजये किमर्थम विलम्बः अद्य विद्यालये कोपि कार्यक्रमः आसीत् तत्र भागं स्वीकृतवती भवती किम् कृतवती अहम् एवम् अध्यापिका किमुक्तवती अध्यापिका सर्वान् श्लाघितवती किन्तु राधा कोलाहलम् कृतवती ताम् एका तर्जितवती सा रुदितवती अनन्तरम् परह्यः स्पर्धा आसीत् किल तत्र नलिनी जयं प्राप्तवती मुख्याध्यापिका पारितोषिकं दत्तवती वयं भवतु किमर्थं विलम्बः तत् न उक्तवती अहं तावत्पर्यन्तम् घटीम एव न दृष्टवती समयम् एव न ज्ञातवती अतः विलम्बः भवतु अहम् अद्य मधुरम् कृतवती ददामि भवती खादतु